श्री स्वामी समर्थ श्री महालक्ष्मी अष्टक श्री गणेशाय नमः नमस्ते स्तोमहामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करे हरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमोऽस्तुते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोऽस्तु ते पद्मासनसीते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यपठेद्भक्तिमान्नरा सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवाकृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणि परमेशी जगन्मातर् महालक्ष्मी महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टमस्तोत्रं यः पठेद्भक्तिमा नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठै नित्यं महापापविनाशनं द्विकालं यः पठै नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवा हितेन्द्रकृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुर सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोऽस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तुते महालक्ष्मी अष्टकस्तोत्रं यः पठेद् पठेद्भक्तिमा नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यम् प्रसन्नवरदाशुमां हितेन्द्र कृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तु दे। ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद् पठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवां हितेन्द्र कृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तु ते पद्मासनसीते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तुते महालक्ष्मी अष्टकस्तोत्रं यपठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवां हितेन्द्रकृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तोमहामाये श्रीपीठेसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तु ते नमस्ते गरुडारूढि कुलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मंत्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे हरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशी जगन्मातर महालक्ष्मी नमोस्तुते श्वेताम्बर धरे देवी नाना नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टक अष्टकस्तोत्रं यः पठेद्भक्तिमान्नरा सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यम् धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवाकृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञि सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवी आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोऽस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मी नमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद् पठेद्भक्तिमा नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशिवा हितेन्द्रकृत श्रीमहालक्ष्मी सम्पूर्णं श्री, श्री गणेशाय नमः नमस्ते स्तोमहामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तुते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मी नमोस्तुते…… ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद्भक्तिमा नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं रदाशुवा हितेन्द्र कृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते हस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते महाशक्ति महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोऽस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मी नमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद्भक्तिमा नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशिवाम् हितेन्द्र कृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते महामाये महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी देवि महालक्ष्मीनमोऽस्तुते सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोऽस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यपठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुरां हितेन्द्रकृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तु महाबाये श्रीपीठेसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मी नमोऽस्तु ते महाशक्ति महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर महालक्ष्मी श्वेताम्बर धरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मी नमोस्तुते महालक्ष्मी महालक्ष्मी अष्टकस्तोत्रं यः पठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठै नित्यं महापापविनाशनं द्विकालं यः पठे नित्यम् धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशिवा हितेन्द्रकृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महावाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मी नमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद् पठेद्भक्तिमान्नरा सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यम् प्रसन्नवरदाशुभा हितेन्द्रकृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढि कुलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तुते दे, सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोऽस्तु ते दे, आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तुते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तु ते स्वरूपिणी, देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यप्पठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवाकृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तु महाबाये श्रीपीठेसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी प्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनसीते देवी, देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद् पठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवाम् हितेन्द्रकृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते महाभाये माये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मार्त् महालक्ष्मी नमोऽस्तु ते महालक्ष्मी अष्टकस्तोत्रं यः पठेद् पठेद्भक्तिमा नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यम् प्रसन्नवरदाशुना हितेन्द्र कृत श्रीमहालक्ष्मी अष्टस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः नमस्ते स्तो महाबाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि मुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोऽस्तु ते आदन्तरहिते देवि आद्यशक्तिमहेश्वरे योगचे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनसीते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवी, देवी नानालङ्कारभूषिते जगत्सिते जगन्मार्त महालक्ष्मीनमोऽस्तुते महालक्ष्मी अष्टकस्तोत्रं यपठेद्भक्तिमान्नरा सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकाल यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नवरदाशुवाम् भितेन्द्रकृत श्रीमहालक्ष्मी अष्टकस्तोत्रं सम्पूर्णम्